ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा। सर्वेभ्यो नमो नमः। अहमस्मि ओंकार हिंगणे, राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपतितः आगतोऽस्मि। अद्य अहं सुभाषचन्द्र महोदयानां विषये किञ्चित् वक्तुं कामे। वसुधायाः मुकुटोपरि मनोयुः सदृशाः सुशोभितस्य अस्य भारतदेशस्य नैकाः वीरपुत्राः अभवन्। तेषु सुभाषचन्द्रबोसवर्याः अन्यतमाः। 97-उत्तर-1800तमवर्षस्य जनवरी मासस्य 23तमे दिनाङ्के उत्कलराज्यस्य कटकमण्डले श्रीमती प्रभावती जानकीनाथ बोसवर्याना एतयोः गृहे जनिम् अलभत्। बाल्यकालात् आरभ्य एव भगवत्सदृशाः स्वामी विवेकानन्द परमहंसयोः तेषां जीवने प्रभावः दरीदृश्यते। विद्यार्जनं समये एव तेषां मनसि स्वतन्त्रतायाः प्रीप्सा, आङ्ग्लजनानां च कृते घृणा उत्पन्ना। अहिंसा परमो धर्मः इत्येकं पङ्क्तिं स्वीकृत्य अहिंसया एव सर्वं कार्यं सिद्धयति इति मतम् अस्वीकृत्य अग्रे द्वितीयं पङ्क्त्यां अहिंसा धर्म हिंसा तथैव च इति पङ्क्तिं स्वीकुर्वन्ताः सुभाषवर्याः भारतस्य स्वतन्त्रताया कृते एका सेना अनिवार्या वर्तते इति आकाङ्क्षया तैः अभारतं भ्रमन् देशान्तरं गत्वा भारतदेशस्य सेना अभवन्। मान्यवर महोदय, यदा 1929तमे जर्मनी देशं प्राप्तं तदा एडोल्फ हिटलर महोदयेन सम्भाषणं कृतं। तदानीं तेन विरचिते माइन् काम्फ् इत्याख्य आत्मकथनरूपग्रन्थे भारतस्य विषये किञ्चित् सम्यक् न लिखितम् आसीत्। एषः हिट्लरः साक्षात् यमसदृशः तानशाह आसीत्, सः येन कोटिसङ्ख्यकान् निर्दोषजनान् मारितवान्। तस्य पुरतः गत्वा तस्य तुटीकथनं केन कर्तुं शक्यते, कस्य पार्श्वे तावत् सामर्थ्यम् आसीत्। परन्तु सुभाषचन्द्र महोदयाः गत्वा तत्र तेषां दोषान् उक्तं। तस्य एतादृश सामर्थ्यम् आसीत्। एतादृश सामर्थ्यं दृष्ट्वा स्वयं हिट्लरः तत्रत्यैः जनैः तत्र किम् एकम् उपाधिः दत्तमासीत्, फ्यूरल् इत्युक्ते महान् नेता। साक्षात् हिट्लर महोदय किमुक्तं, भवान् तु एडल्फ हिट्लर फ्यूरल् आफ् इण्डिया इति उपाधिं तेन दत्तम्। यदा सुभाषचन्द्र महोदयस्य एकः स्वप्नः आसीत्, स्वतन्त्र भारते ध्वजारोहणं कृत्वा लाल किलायाम् उपरि विजयोत्सवं करिष्यामः इति। तहि एतदर्थं दिल्ली चलो, तुम मुझे खून दो मैं तुम्हें आजादी दूंगा इत्यादि उद्घोषः दत्तः। परन्तु 75 वर्षेभ्यः लाल किला उपरि ध्वजारोहणं भवति, उत्तोलयन् अस्ति। परञ्च मान्यवर महोदय, सुभाषचन्द्र बोसवर्याः अस्माकं पुरस्तात् अस्माकं समक्षे न वर्तन्ते इति मनसि पीडा वर्तते। परन्तु यदा यदा अगस्त मासस्य 15 दिनाङ्के लाल किला उपरि प्रधानमन्त्रिणा ध्वजारोहणं क्रियते, तदनन्तरं जय हिन्द इति घोषः एकरूपेण एककण्ठेन मन्त्ररूपेण गगने गुञ्जायमानं भवति। तदा तदा अस्माकं शरीरे, अस्माकं हृदये, अस्माकं समक्षे महान् नेता सुभाषचन्द्र महोदयस्य उपस्थितिं वयम् अनुभवामः। एतदर्थं वयमद्य तेषाम् आविर्भावदिवसः पराक्रमरूपेण वयं पालयामः। मान्यवर महोदय, महापुरुषाः कदापि न म्रियन्ते। तेषां शरीराः म्रियते, परन्तु तेषां ये विचाराः सन्ति, ये आचरणाः सन्ति, तेषां ये सामर्थ्याः सन्ति, ते अस्माकं शरीरे अस्मासु वर्तन्ते एव। परन्तु भगवद्गीतायामपि लिखितमस्ति, न जायते न म्रियते वा कदाचित्, न अयं भूत्वा न भविता वा न भूया, अजो नित्य शाश्वतोऽयं पुराणो, न हन्यते हन्यमाने शरीरे, न हन्यते हन्यमाने शरीरे। जय हिंद, जय भारत, जय सुभाष चंद्र बोस।